સનાતન ધર્મની શક્તિ જેને સ્પર્શે તેને પોતાનો બનાવી લે. આ વ્યક્તિએ કોઈ દબાણ, કોઈ લાલચ, કોઈ ડર વિના હિન્દુ રીતિ રિવાજો અને પૂજા સ્વયં ओम नारायणाय नमः उमाध्वाय नमः गोविंदाय नमः विष्णवे नमः ओम वर्षदं सीताराय नमः ऋषिकेशाय नमः पद्मार्भाय नमः रामोठाराय नमः भास्त्रे ओम शंखराय नमः गरुडाय नमः मनोहराय नमः परोशतमाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हराय नमः कृष्णाय नमः ओम केशवाय नमः ओम नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः ओम वर्षधरं जगद्गुरुं सीताराय नमः ऋषिकेशाय नमः पद्मार्भाय नमः रामोठाराय नमः वासुदेवाय नमः चिंतनाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः ओम वरोषितमाय नमः अधोक्षजाय नमः ओम नरसिंहाय नमः अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः हराय नमः कृष्णाय नमः ओम तद्विष्णो परमं पदकं सदा पश्यन्ते सूर्यदेव चक्षुरादतं तद्धे प्रासो विभन्यवो जाग्रवं सस्समिन्दिते विष्णु यत्परमं पदम्. જબરદસ્તીથી થોપાયેલું ધર્મ કેટલો સમય ટકી શકે? સનાતન ધર્મની શક્તિ જેને સ્પર્શે તેને પોતાનો બનાવી લે. આ વ્યક્તિએ કોઈ દબાણ, કોઈ લાલચ, કોઈ ડર વિના હિન્દુ રીતિ રિવાજો અને પૂજા સ્વયં ओम नारायणाय नमः उमाध्वाय नमः गोविंदाय नमः विष्णवे नमः ओम वर्षदं जगद्गुरुं सीताराय नमः ऋषिकेशाय नमः पद्मार्भाय नमः रामोठाराय नमः भास्त्रे ओम शंखराय नमः गरुडाय नमः मनोहराय नमः परोशतमाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हराय नमः कृष्णाय नमः ओम केशवाय नमः ओम नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः ओम वर्षधरं जगद्गुरुं सीताराय नमः ऋषिकेशाय नमः पद्मार्भाय नमः रामोठाराय नमः वासुदेवाय नमः चिंतनाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः ओम वरोषितमाय नमः अधोक्षजाय नमः ओम नरसिंहाय नमः अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः हराय नमः कृष्णाय नमः ओम तद्विष्णो परमं पदकं सदा पश्यन्ते सूर्यदेव चक्षुरादतं तद्धे प्रासो विभन्यवो जाग्रवं सस्समिन्दिते विष्णु यत्परमं पदम्. જબરદસ્તીથી થોપાયેલું ધર્મ કેટલો સમય ટકી શકે?